चैनल को शेयर करें, सब्सक्राइब करें, नए पोस्ट पाने के लिए बेल आइकन दबाएं। धन्यवाद। सिद्ध मंत्र तंत्र पर आपका स्वागत है। यहाँ हर शब्द एक रहस्य है, हर मंत्र एक द्वार है और वह द्वार उन्हीं के लिए खुलता है जो सच्चे मन से दहलीज पर आते हैं। यह वह पथ है जहाँ विज्ञान रुक जाता है और शक्ति शुरू हो जाती है, जहाँ टूटे हुए इंसान जुड़ते हैं, हारे हुए साधक जीतते हैं और असंभव संभव हो जाता है। आज उस द्वार की चाबी आपके हाथ में है। बात उन दिनों की है जब राजस्थान के एक छोटे से कस्बे में एक युवक रहता था। नाम था सोमनाथ। सोमनाथ पढ़ा लिखा था, मेहनती था, परंतु उसके जीवन में एक ऐसा पेचीदा मामला आ गया था जिसका कोई हल नजर नहीं आता था। उसके पिता की जमीन पर किसी ने धोखे से कब्जा कर लिया था। वकील थे, कोर्ट था, पर सच्चाई थी कि सोमनाथ के पास कोई सबूत नहीं था। रात रात भर जागता, सोचता, क्या करूं, कहाँ जाऊं, कौन बताएगा मुझे सही रास्ता। एक रात उसकी माँ ने कहा, बेटा, जब इंसान के पास कोई रास्ता नहीं बचता तो भगवान स्वयं रास्ता दिखाते स्वप्न में। सोमनाथ ने कहा, माँ, यह सब बातें हैं। माँ ने कहा, बेटा, उज्जैन जा, वह नगरी जहाँ स्वयं महाकाल विराजते हैं, जहाँ की मिट्टी में शिव की शक्ति है, जहाँ की हवा में मंत्र घुले हुए। उसी पावन नगरी में एक अति गोपनीय और दिव्य मंदिर है, स्वप्नेश्वर महादेव का। वहाँ जा, उनके चरणों में अपना दुख रख, वे स्वयं उत्तर देंगे। उज्जैन, मध्य प्रदेश की वह पवित्र भूमि जिसे अवंतिका, कनक श्रृंगा और कुशस्थली जैसे अनेक नामों से जाना गया है। यह वही नगरी है जहाँ शिप्रा नदी के तट पर सृष्टि के आरंभ से शिव की शक्ति प्रवाहित होती रही है। यह सप्तपुरियों में से एक है, मोक्षदायिनी नगरी जहाँ महाकालेश्वर ज्योतिर्लिंग स्थापित है। वह शिव जो काल के भी काल है और इसी उज्जैन के पावन धरती पर महाकाल की नगरी के गोद में स्थापित है स्वप्नेश्वर महादेव। यह वह स्थान है जहाँ सदियों से साधक, तांत्रिक और सामान्य भक्त अपने जीवन के अनसुलझे प्रश्नों का उत्तर लेकर लौटे हैं। कहते हैं, जो सच्चे मन से स्वप्नेश्वर महादेव के द्वार पर जाता है वह कभी खाली हाथ नहीं आता। सोमनाथ उज्जैन पहुंचा। शिप्रा नदी के घाट पर उसने स्नान किया। पहली बार उसे एक अजीब सी शांति मिली, जैसे उस नगरी की हवा ने उसे थाम लिया हो। वह स्वप्नेश्वर महादेव के मंदिर पहुंचा। वहां की उपस्थिति में कुछ अलग ही था, एक दिव्य स्पंदन, एक अदृश्य ऊर्जा जो भीतर तक छू रही थी। उसने भगवान के चरणों में सिर रखा और मन ही मन कहा, प्रभु, मुझे रास्ता चाहिए। उस रात उसने पहली बार स्वप्नेश्वर महादेव का मंत्र जपा। तीसरी रात उसे स्वप्न आया। उसने उसमें देखा कि उसके पड़ोसी के घर की एक पुरानी दीवार के पीछे एक दस्तावेज छुपा है। स्वप्न इतना स्पष्ट था कि सुबह उठकर उसका दिल कांप रहा था। उसने वह जगह खोजी और वहाँ सच में एक पुराना कागज मिला, वही कागज जो उसके पिता की जमीन की असली सबूत था। उस दिन सोमनाथ समझ गया, उज्जैन की वह यात्रा व्यर्थ नहीं गई थी। स्वप्नेश्वर महादेव ने उत्तर दे दिया था। स्वप्नेश्वर महादेव त्रिनेत्रधारी शिव का वह दिव्य स्वरूप जो स्वप्न के अधिपति है, जिनके तीन नेत्र भूत, भविष्य और वर्तमान को एक साथ देखते हैं। उज्जैन की पावन भूमि पर स्थापित इनका यह स्वरूप अत्यंत जागृत और सिद्ध माना गया है। इनकी उपासना से साधक को स्वप्न में सत्य का दर्शन होता है, जीवन की उलझी समस्याओं को उत्तर मिलता है और वह मार्ग दिखता है जो जागते हुए कभी नहीं दिखता। जिसके जीवन में कोई निर्णय अटका हो, कोई सत्य छुपा हो, कोई रास्ता बंद हो, उसके लिए यह साधना एक वरदान है। साधना विधि इस प्रकार है। सोमवार की रात्रि इस साधना के लिए सर्वश्रेष्ठ है। शिवरात्रि अथवा प्रदोष तिथि पर की गई साधना विशेष फलदायी होती है। रात्रि सोने से पूर्व स्नान करें, श्वेत वस्त्र धारण करें, आसन भी श्वेत रंग का ले, मुख उत्तर दिशा की ओर रखें, सामने शिवलिंग अथवा भगवान शिव का चित्र स्थापित करें, घी का दीपक जलाए, बेलपत्र, श्वेत पुष्प और चंदन अर्पित करें, धूप जलाए, आंखें बंद करें, स्वप्नेश्वर महादेव का ध्यान करें। उनके तीन नेत्र, उनका पिंगल वर्ण, उनका विश्वरूप और मन में अपना प्रश्न, अपनी समस्या अथवा अपनी मनोकामना एक बार स्पष्ट रूप से कहे। उसके पश्चात मंत्र का जाप करें, कम से कम एक माला अर्थात 108 बार रुद्राक्ष की माला से जाप करें। जाप पूर्ण होने के बाद सीधे शयन करें, किसी से बात ना करें, फोन ना देखे, मन शांत रखे और भगवान पर पूर्ण विश्वास रखे। स्वप्न में जो संकेत मिले उसे सुबह उठते ही लिख ले। यह साधना लगातार 7 सोमवार करें। प्रिय साधकों, अगर आप ऐसी दुर्लभ और गोपनीय साधनाएं सबसे पहले पाना चाहते, विशेष विधि और मंत्र जानना चाहते, तो अभी सिद्ध मंत्र तंत्र मेंबरशिप ज्वाइन करें। उपासक सदस्य बने और मेंबर्स ओनली साधनाओं तक पहुँचे, परम साधक बने और विशेष तंत्र विद्याओं का लाभ उठाए। मेंबरशिप ज्वाइन करने के लिए लिंक डिस्क्रिप्शन में है। एक बड़ी और ख़ास घोषणा, बहुत जल्द सिद्ध मंत्र तंत्र पर एक नई विशेष स्टेप जुड़ने वाली है। इस स्टेप्स के माध्यम से आप सीधे व्हाट्सएप पर हमसे जुड़ सकेंगे। अपनी कोई भी समस्या साधना से जुड़ी हो, जीवन की किसी भी परिस्थिति से जुड़ी हो, सीधे बता सकेंगे और उस समस्या के अनुसार आपको व्यक्तिगत समाधानकारक उपाय दिए जाएंगे। यह सुविधा सीमित साधकों के लिए होगी, इसलिए चैनल को सब्सक्राइब करके बेल आइकॉन दबाएं ताकि यह घोषणा होती ही आप सबसे पहले जुड़ सके। धन्यवाद। ओम नमो त्रिनेत्राय पिंगलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्न कथ्य में तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिंगलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्न कथ्य में तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिंगलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्न कथ्य में तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिंगलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्न कथ्य में तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिंगलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्न कथ्य में तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिंगलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्न कथ्य में तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिंगलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्न कथ्य में तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिंगलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्न कथ्य में तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिंगलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्न कथ्य में तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिंगलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्न कथ्य में तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिंगलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्न कथ्य में तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य में तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य में तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य में तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य में तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य में तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य में तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य में तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य में तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य में तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य में तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य में तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य में तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य में तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य में तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे। तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। ॐ नमो त्रिनेत्राय पिङ्गलाय महात्मने वामाय विश्वरूपाय स्वप्नाधिपते नमः। मम स्वप्नकथ्य मे तथ्यं सर्वकार्य स्वश्वेतः त्रिया सिद्धि विद्या तत् प्रसादानो महेश्वरे। चैनल को शेयर करें, सब्सक्राइब करें। नए पोस्ट पाने के लिए बेल आइकन दबाएं। धन्यवाद।